तस्मै श्रीगुरुमूर्तये नमः। दक्षिणामूर्तये नानाच्छिद्रघटोदरस्थितमहादीपप्रभाभास्वरं ज्ञानं यस्य चक्षुरादिकरणद्वारा बहिस्पन्दते जानामि तमेव भान्तमनुभूति समस्तं जगत् तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये देहं प्राणपेन्द्रियजलां विदुः श्रीबालान्धजडोपमा त्वहमिति भ्रान्ता प्रसंवादिनः मायाशक्तिविलासव्यामोहसंहरणे तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये राहुग्रस्त दिवाकरेन्द्र सदृशो माया समाच्छादनात् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये बाल्यादिश्यजागृतादिश तथा सर्वावस्थास्वपि व्यावृत्तास्वर्धमानमहमित्यन्तः स्वात्मानं प्रकटीकृतां योमुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वामि सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राद्यात्मना भेदतः स्वप्ने जागृति वा येष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये नमः। इदं दक्षिणामूर्तये नलोम्बरमहरन्नाथो हिमां चक्रवाल इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते यस्मात् परस्मात् तस्मै श्रीगुरुमूर्तये नमः। दिवामिति स्फुटीकृतमिदं यस्मात् महाविभूतिसहितं स्यादीश्वरत्वं स्फुटं एतदपुनष्टदा परिणतं मैश्वर्यमध्याः वटविटवसमीपे भूमिभागे देवं यत्मरणं तच्चेदक्षं नमः। चित्रं वटतरुणमूले गुरुर्युवा मौनं व्याख्यानं शिष्यास्तु छिन्नसंशयः। ओं नमो भगवते तुभ्यं वटमूलनिवासिने प्रज्ञामेधादिसिद्धिदायिने माये नमः। ओं नमो भगवते तुभ्यं वटमूलनिवासिने अनैकनिरताङ्गाय नमः। रुद्राय शम्भवे एतावता बौद्धानां क्षणिकविज्ञानवादं निरस्य स्वभाववादिनां मतं इति 90 पर्यन्तम् आसीत्। या अस्माभिः 90 श्लोक पर्यन्तं विचारितं। 90 इति अस्ति पूर्वं किञ्चित् पूर्वमेव उपलब्धिः पुनर्ज्ञेया प्रमाणान्तरगोचरा 82
अपोहवादः खण्डितः। शून्यत्वे सति तस्याः स्यात् तस्मात् बौद्धम् अयुक्तिमत् अन्यत्र युज्यते पोह शब्दार्थानाम् असंगमा। तस्मात् शैवमतात् अन्यत्र बौद्धमत इति अस्मत् शैवमतात् अन्यत्र बौद्धमत इति भावः शब्दार्थानाम् असंगमात् शब्दार्थयोर्मध्ये वाच्यवाचकसम्बन्धः स्वीकारात् बौद्धैरिति विशेषः अपोहः व्यावृत्तिः युज्यते संगतिम् आप्नोति। किन्तु असौ अपोहः इथ शिवाद्वैतसिद्धान्ते निपद्यते। अनुपपत्तौ हेतुमाह सर्वस्य सर्वभावत्वात् इति। कः अत्र तु शब्दार्थयोरविनाभावः शिवयोरैक्ये विषये उदाहरणं कथं भगवन्? प्रपद्यते। अत्र अनेन उक्तं यत् अपोहवादः अन्यापोहवादः बौद्धानामेव तावत् मतम् अस्ति अस्माकं नहि। शैवे अपोहवादः न स्वीक्रियते अपि तु अविनाभाव एव शिवयोरिव अविनाभावः स्वीक्रियते स्थाप्यते च। शब्दार्थाविव संपृक्तौ जी। शब्दार्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। शिवाद्वैत सिद्धान्ते नोपद्यते अनुपत्तौ दृष्टान्तमाह हेतुमाह सर्वस्य सर्वभावत्वात् तथा चोच्यते नानात्मभावे शैवे वा भेदवादिनी सर्वस्य सर्वरूपत्वं सर्वात्मत्वम् अवारितम्। शिवदृष्टि इत्यस्मात् एव षष्ठे आनिक्ये उक्तं नानात्मभावे शैवे वा भेदवादिनी अभेदवादिनी शैवे और शैवाद्वैते उभयत्र अनात्मभावः कथमपि स्वीकार्यं नास्ति। कथं सर्वस्य सर्वरूपत्वं सर्वात्मत्वम् अवारितम्। सर्वस्य सर्वरूपत्वम् आत्मनः सर्वरूपत्वं शिवस्य सर्वरूपत्वे सति अनात्मभावः तु अंजसैव निरस्यते। ननु कथं सर्वं सर्वात्मकम् इति यावता क्षणिकत्वेन अर्थक्रियाकारित्व तद्भिन्नत्वेन च पदार्थानां परस्परभिन्नात्मकत्वम् इति तथा चोक्तं बौद्धमतावलम्बिभिः। वर्षातपाभ्यं किं व्योम्नश्चरमणि अस्ति तयोः फलम् चर्मोपश्येत् सो नित्यः खतुल्यश्चेत् चेदसत्फलः। चर्मोपश्चेत् सो नित्यः सर्वत्र संवितेः सर्वज्ञः शिवः इति अत्र बौद्धानाम् अत्र काचित् विप्रतिपत्तिः दीयते। वर्षातपाभ्यां किं व्योम्नश्चर्मण्यस्तयोः फलं वर्षेण चर्म इत्यादौ वर्षातपयोः बाधकत्वं भवति। वर्षासु चर्म आर्द्रं भवति तपसा संकुचायते। चर्मोपश्येत् सो नित्यः। व्योम्नः वर्षातपाभ्यां किं व्योम्नश्चर्मण्यस्ति तयोः फलं वर्षातपाभ्यां फलं चर्मोपश्येत् सो नित्यः खतुल्यश्चेत् असत्फला। बौद्धानां मते यत् चर्मोपश्येत् सो नित्यः इति उक्तं संवित्ते सर्वत्र शिवः ननु कथं सर्वात्मकत्वम् इति तस्मात् सर्वः संविद्मयो यस्यासौ सर्वसंवित्तिः तस्य सर्वसंवित्तेः शिवस्य सर्वत्र सत्त्वात् तत् सर्वं बौद्धानां समुदाहृतं विनिवारितम्। येऽपि विकल्पाः चतुर्विधमहाभूतातिरिक्त आत्मनो अस्तित्वाभावः तस्यानित्यत्वम् अनुमानादेरप्रामाण्यम् इत्यादि स्वरूपाः चार्वाकैरुक्ताः तेऽपि सर्वसंवित्तेः शिवस्य सर्वात्रिकत्वे न बाधकः। अत्र हेतुमः सर्वत्र इति शिवस्य च अजडत्वतः चैतन्यस्यत्वात् अत्र शिवस्य एभ्यः अपि अन्तरङ्गत्वात्
आकाशादपि अन्तरङ्गत्वात् यत् अनेन व्योम्नि तस्य वर्षातपाभ्यां व्योम्नः कश्चित् व्योमनि कश्चित् विकृतिः न भवति व्योम्नः, किन्तु चर्मणः एव तत् वर्षातपाभ्यां चर्मसु एव तत्फलं दृश्यते। तत्सर्वं सर्वं निरसितं सर्वत्रम् अजड अर्थात चैतन्यं विद्यमान संसारे समस्त पदार्थाः शिवात्मका शिवस्वभावतः सन्ति। शिवश्च अजडः और तस्य तौ घटात् आदौ यस्य सम्बन्धसमुदायः इस सांख्यदर्शने वर्तते अथवा कारिका वर्षातपाभ्यां किं योगनश्चर्मण्यस्ति तदयो फलम् एतेषां बौद्धानां किञ्चित् इति मन्ये। कश्चित् ग्रन्थः भवति बौद्धानामेव इति मन्ये। तथा च उक्तं बौद्धमतावलम्बिभिः इति उक्तमस्ति। यत् कोष्ठे सांख्यदर्शन इति नहीं सम् इति उच्यते, सर्वदर्शनसङ्ग्रहः इति। अच्छा, सर्वदर्शनसङ्ग्रहे बौद्धसमार्थं विनिवारितं सर्वासंवित्तयोः यस्यासु सर्वसंवितिः तस्य सर्वसंवितेः शिवस्य सर्वत्र सत्त्वात् तत्सर्वं बौद्धानां समुदाहरितं विनिवारितम् अर्थात् खण्डितम्। सर्वत्र सर्वसंवित्तेः तत्सर्वं विनिवारितं विकल्पा येऽपि चार्वाकैरुक्तास्तेऽपि न बाधकाः सर्वत्र सारभूतत्वात् सर्वत्रैव अजडत्वतः स्वभावस्वभावत्वात् अभावस्यापि भावतः। सर्वत्र सारभूतत्वात् एकत्र हेतुः सारभूतत्वम् और अजडत्वम् और सर्वभाव स्वभावत्वात् अभावस्यापि भावतः यत् अभावः अपि भाव एवं कृत्वा घटात्मकादैः पदार्थपदयोग्यतः अभावस्य कपालादिरूपत्वात् वस्तुतः स्थिताः। अभावस्यापि वस्तुत्वे न विनाशोऽस्ति कस्यचित् अभावस्यापि करणे सम्पत्तिर्नोपपद्यते। अभावस्यापि वस्तुत्वे कस्यचित् अपि विनाशः नास्ति, येषां मते अभावः विनाशः न भवति। अभावस्यापि करणे सम्पत्तिर्नोपपद्यते। तो अभावस्यापि सद्भावात् अभावस्यापि कपालादिरूपत्वात् वस्तुतः स्थिताः। तो एवं सति चार्वाकानाम् और बौद्धानाम् उभयोः मतम् अत्र खण्डितं वर्तते। कुण्डलादिषु भावेषु सर्वदैवस्य वर्णता अखण्डितैवास्ते शिवता सर्वगामिनी। यथा सुवर्णः सर्वभावेषु कटककुण्डलादिषु सुवर्णता सदैव वरीवर्ति, तद्वत् तैः व्याप्तैः अखण्डिता एव ते आस्ते एवं शिवता अपि सर्वगामिनी। सर्वत्र शिवस्य सद्भावः शिवस्य सर्वत्र शिव एव सर्वात्मभावेन स्थितः इति यावत्तु निर्विवादः। सर्वज्ञानातिरेकत्वे स्थिति वक्ष्यसि किं सुखे दर्शने यच्च नानात्वं बन्धमोक्षौ उदाहरतौ। सर्वज्ञानातिरेकत्वार्थात् संसारे शिवस्वरूपे ज्ञप्तिमात्रे शिवे शिवं विहाय अन्यत्र किमपि नास्ति, स एव सर्वातिशायी स एव इति सिद्धे सति भवतां दर्शने किम् अन्यत् किं वक्तव्यम्। अत्र किं वक्तव्यम् इति येषां दर्शनानां शिवस्य सद्भावविषये यत् येषां विप्रतिपत्तयः सन्ति तासां निरासः क्रियते, दर्शनानां निरासः न भवति। औन्मुख्येन सर्वेषामेव दर्शनानां समर्पकत्वात् दर्शनेतरा निन्दया यद्वा तद्भूमिका सर्वदर्शनस्थितयः इति सूत्रेण ये सर्वेपि दर्शनाः स्वातन्त्र्येण एव येषाम् अत्र गतिः नास्ति, यतोहि केवलं शिवात्मैक्यम् और शिवस्यैव सर्वात्मत्वम् अस्मिन्नेव शैवाद्वैते ईश्वराद्वैते स्थाप्यते, तदैव ईश्वराद्वैतम्
शिवम यत्र दर्शने यच्च नानात्वं बन्धमोक्षा उदाहृतौ मलिनत्वम् आत्मनः प्रोक्तं सर्वभावेषु भेदिता सत्यमुक्तम् आरुरुक्षु तत्तत् क्रमप्रतिपत्तये। कथम न कथमपि वक्तुं शक्नोषि ननु शैवदर्शनेऽपि नानात्वं बन्धमोक्षादिकं च उच्यते इति कथमुच्यते सर्वगामिनी शिवता खण्डिताति। इदानीं शैवैकदेशिनः ये शैवेषु अपि केचन भेदवादिनः भवन्ति। ते केवलं शिवभक्तिम् एव इच्छन्ति और जीव शिवयोः प्रकृति शिव प्रकृति जीव एतेषां सर्वत्रानुद्दिश्य प्रोक्तं शैवदर्शने अपि बन्धमोक्षव्यवस्था केचित्सु न स्वीक्रियते। केचित्सु यस्मात् शैवदर्शने पदार्थानां नानात्वमुक्तं पशुरूपाणां जीवात्मनां च बन्धमोक्षौ कथितौ। पाशबद्धो भवेज्जीवः पाशमुक्तः सदाशिवः। आत्मनां पशुकल्पानां जीवानां मलिनत्वं। जीवाः अपि आणवादि मलिमसाः भवन्ति, आणवाः भवन्ति। आणवम् आय्य कार्ममलत्वम् उक्तम् और जीवानाम् ईश्वरे येषाम् अपि वर्तते। ब्रह्मणा आणवं प्रोक्तं महाकालसंहितायां वर्तते। ब्रह्मणः आणवं प्रोक्तं विष्णु मायेयं विष्णु स्मृतं कार्मिकं रुद्रस्य ईश्वरस्य ऐश्वर्यं मलम्। अच्छा। हाँ जी, सदाशिवे अहंकार परशंभो किंचन एवं तत्र पंच मलानि सन्ति। सर्वेषु भावेषु पदार्थेषु भेदितः भेदश्च प्रोक्तः एतत् सर्वं सत्यमेव उक्तं किन्तु तत् एषा सत्योक्ति आरुरुक्षोः शैव साधनां क्रमप्रतिपत्तये प्रविविक्षोः क्रमप्रतिपत्तये क्रमविज्ञानाय उक्तम् इति शेषः। लौकिकस्य व्यवहारबुद्ध्या तत्सर्वं शास्त्रे उक्तम्। व्यवहारं किन्तु तत् आरुरुक्षोः यावत् स्वात्मा भेदेन शिवत्वं न प्रतिविज्ञायते, शिवतत्त्वं न प्रतिविज्ञायते तावत् तेषां क्रमिकज्ञानाय येषां विकासाय भवति एवं प्रोक्तं। तथा चाहु व्यवहारमनाश्रित्य परमार्थो न दृश्यते, परमार्थम् अनागम्य निर्वाणं नाधिगच्छति। माण्डुक्यकारिकायां वर्तते। अच्छा, ये मन्ये माण्डुक्यकारिका तु अस्य टीका वृत्तिकारेण प्रमाणीकृता, भागवतेऽपि अस्ति। न सूरयो हि व्यवहारमेनं तत्त्वावमर्शेन सहा मनन्ति। ये रघुगण संवादे श्रीमद्भागवते सप्तमे स्कंदे अगोविद कोविदवादवादान् वदस्यथो नादिविदां वरिष्ठः न सूरयो हि व्यवहारमेनं तत्त्वावमर्शेन सहा मनन्ति। एनं व्यवहारं तत्त्वतः यत् निर्णीतं तत् सिद्धान्तितं भवति। यत् व्यवहारदशायां मन्दमध्यानाम् उपकाराय यद्वा तत्र मुख्ये व्युत्पादयितुं यत् येषाम् उपक्रमः अस्ति तत् मुख्यः सिद्धान्तः नास्ति। तो शैवागमे शैवाद्वैते ईश्वराद्वैते अद्वैतम् एव तावत् प्रतिपादनीयं भवति। तस्य अधिगन्तुं यत् परंपरया समर्पिकत्वं परंपरया यद्वैतादि आग्रहः वर्तते, नानात्वं यत् स्वीकृतं तत् अस्माकं मुख्यं नास्ति, मुख्यः सिद्धान्तः नास्ति। व्यवहारमनाश्रित्य उपायाः शिक्ष्यमाणानां बालानाम् उपलालना असत्ये वर्तमनि स्थित्वा तथा सत्यं समीयते। यापि उपायाः ये केचन उपायाः सन्ति ते सर्वे मन्दमध्यानां यत्रो साध्यसाधनत्व भ्रमः भवति। कथं भगवान् जी यत्र साध्यसाध्यत्वं साधकत्वं साध्यसाध्यत्वं भ्रमः भवति। साध्यसाध्यत्वम् उपेयोपयात्मकत्वं तत्र उपायः शिक्ष्यमाणानां बालानाम् उपलालना। उपायेषु कार्यब्रह्मणि उपास्य ब्रह्म कार्यब्रह्म एव भवति किम्?
उपास्यं ब्रह्म कार्यं ब्रह्म भवति। कार्यब्रह्म भवति, कार्यब्रह्मणि एव तावत् तेषां गतिः भवति। उपासनाश्रितो धर्मो जाते ब्रह्मणि वर्तते, प्रागुत्पत्तेरजं सर्वं तेनासौ कृपणः स्मृतः। तो यह भी तथैव योजनीयं। ये उपायम् आश्रित्य तत्र शिव आत्मनः शिवत्वं ये तथैव न जानन्ति, तथैव नाम न ध्यायतो न जपतो एवमेव शिवाभासः तं नुमः तं नुमः भक्तिशालिनः। बलदेवाचार्य एव तत्र लिखति, न ध्यायतो न जपतो यस्य स्यात् अयत्नतः एवमेव शिवाभासः तं नुमः भक्तिशालिनः। तो ध्यान जप इत्यादि उपाय मंत्रेण एव यस्य शिवसद्भावः आत्मनः शिवः स्वात्मा भेदेन यस्य स्फुरति स्मरणा जायते तं नुमः इति अस्य अर्थः। उपाय साध्य उपाय जालम अन्यत्र भी लिखति, उपाय जालम न शिवं प्रकाशयेत् घटेन किम उपाय जालम न शिवं प्रकाशयेत्। यहाँ भी पुरुष व्यापार तंत्राभावः एभ्यः स्वीक्रियते शैवाद्वैते। ईश्वराद्वैते अद्वैतीषु इव यहाँ भी ये स्वीक्रियते पुरुष व्यापार तंत्राभावः। भव्यो ब्रह्म भव्यः धर्मः भूतं ब्रह्म पुरुष व्यापार तंत्राभावः भावात् नहीं पुरुष व्यापार तंत्राभाव भाष्ये शंकर भाष्ये किमस्ति पुरुष व्यापार तंत्रत्वं नास्ति इति भावः। यदि व्यावहारिके जगति वर्तमानानां नानात्वादीनां चर्चा न क्रियेत एकरूपत्वे अर्थचैकस्यैव तत्त्वस्य सर्वत्र सिद्धान्ततया प्रतिष्ठा स्यात् तदा व्यवहार जगति वर्तमाननानात्वरूपस्य सिद्धान्ततया च वर्तमानैकरूपस्य परस्परभिन्नत्वात् शास्त्रस्य सिद्धान्ते किं वा परशिवस्य एकत्वे सार्वत्रिकत्वे च विचिकित्सा संदेहः प्रवर्तते। बोधं विना व्यावहारिके जगति वर्तमानस्य नानात्वादे ज्ञानं विना असौ परमार्थोपलब्धिपथम् आरुरुक्षोः। ये आरुरुक्षोः इति यत् उक्तम्, आरुरुक्षोः तत् क्रमप्रतिपत्तये। आरुरुक्षोर्मुनेर्ज्ञानं कर्मकारणमुच्यते, योगारूढस्य तस्यैव श्रमः कारणमुच्यते। यतो हि ब्रह्म कर्म साध्यम नास्ति, कर्म फलम नास्ति। आत्मा वेदांत रीत्यापि आत्मा कर्मणः फलम नास्ति। आप्यपाक्य ज्ञेय आप्यपाक्य संस्कार्य अन्यत् विकार्यत्वाभावात् विकार्यत्वादीनाम् अभावात्। एवमेव शैवेपि यावतारुरुक्षा यावत् नारूढाः तावत् तस्मै कर्मोपास्य इत्यादिकं तस्य प्रतिपत्तये और मोक्ष क्रमादीनाम् उपदेशः तावदेव भवति, तस्य मुख्यत्वं न भवति। सत्यमुक्तम् आरुरुक्षोः तत्क्रमप्रतिपत्तये अन्यथा एकरूपत्वे विचिकित्सा प्रवर्तते। विना बोधं प्राथमिके निर्यत्नश्च भवेदसौ बन्धमोक्षाद्यभावेन निर्मलोऽत्र करोति किं न च वा प्रत्ययं गच्छेत् झटिति एकोक्तिमात्रतः। एवं विधत्तरः दीयते यदि पुरा नानात्वं नोपदिश्येत तर्हि निरसनं कस्य स्यात्। यावत् आरुरुक्षुः यस्य शिवैक्ये यस्य शिवैक्यस्य अधिजिगिमिषा वर्तते तावत् प्रतिपत्त्यर्थं किमपि तु वक्तव्यं। तस्य प्रतिपत्त्यर्थं यत् अस्माभिः यत् उक्तं तत् मुख्यं नास्ति। नानात्वे परशिवस्य एकत्वे सार्वत्रिके च विचिकित्सा संदेहः वर्तते। यावत् संदेहः तद्बोधं विना तस्य बोधे जाते सति एवं मुख्यः सिद्धान्तः प्रतिपादनीयः यत् सर्वत्र शिवात्मभावः। बन्धमोक्षादिभावेन निर्मलोऽत्र करोति किम्। यदि बन्धमोक्षानि अत्र शैवमते अस्मदादिषु इव
जी। ईश्वराद्वैते बन्धस्यपि आगन्तुकत्वं मोक्षस्यपि आगन्तुकत्वं मन्यते। अच्छा। कथम्? अत्र तु बन्धः कथं? सा विद्या तत्कृतो बन्धस्तन्माश्रो मोक्ष उच्यते। बन्धः नाम कश्चित् निकटज्वादिभिः बन्धनं बन्धः न भवति। तद्वत् इहापि येषां मतेऽपि बोधं विना बन्धः भवति, ज्ञानं विना व्यावहारिके जगति अपि तो तस्य यदि बोधं बन्धमोक्षाद्यभावेन निर्मलोऽत्र करोति किं तत्र निर्मलः मलादिरहितः आणवादिमलरहितः तस्य किमपि कार्यं नास्ति, न च वा तस् प्रत्ययं गच्छेत् झटित्येकोक्तिमात्रतः। तदाभावे निर्मलः सन् अस्मिन् संसारे किं करोति जीवः न किञ्चित् कुर्यात्यः यतो हि मलाक्तः आदौ येषां शिवात्मभावे नानात्वं निरस्य इदानीं यत् वादिना आक्षिप्तं यत् इमे मलिमसाः भवन्ति आणवादयः तत्तु शिवे मलानां स्पर्शः न भवितव्यः। यदि सर्वात्मा शिवः तर्हि ये त्रिविधं मानवादि मलं कथं दृश्यते? अस्य वादिनः प्रत्युत्तरम् अत्र दीयते। तदर्थम् उक्तमीशेन न परार्थविवक्षया अनेकेषाम् अणूनां च कथमेकत्र संस्थितिः अमूर्तत्वादि भवेदमूर्तत्वेऽपि वस्तुत्वे संस्करो योगतः। तो अब इदानीं कथ्यते अग्रे यत् अनेकानाम् अणूनां जीवानाम् एकस्मिन् एव स्थाने अवस्थितिः कथं भविष्यति? तस्य अमूर्तत्वात् प्रकाशादिवत् अणवः अमूर्ता भवन्ति येषां मते। अन्यत्र जीवशिवी पदेन निर्दिष्टाः अणवः अमूर्ता भवन्ति। तो येषाम् एकत्र स्थितिः कथं सम्भवति? स तु ईशः नानासत्तास्वरूपः स्वस्मिन् क्रीडावशात् स्वयं स्वात्मानं संस्करोति। यथा एकस्मिन् एव स्थाने देशाद्यपेक्षया व्याप्तिव्यापकभावः भवति। एकस्मिन् एव स्थाने देशाद्यपेक्षया वस्तुत्वे संस्कर व्याप्यः सत्यते अपेनापरे कथं परस्परेण व्याप्यत्वात् व्याप्तिव्यापकता भवेत्। तत्र शिवस्य सर्वव्यापकत्वम् आशंक्यते। यदि सर्वव्यापकः शिवः एकदेशे व्याप्तः स्यात् अन्यं देशं कथं व्यापयति? यतो हि व्याप्तिव्यापकभावः कस्मिंश्चित् विशेषम् उद्दिश्य वदति। परस्परेण व्याप्यत्वात् व्याप्यव्यापकता भवति। व्यापकता तर्हि एव भवति यदि उभयत्र एक एव सत्ता व्याप्यते वर्तते। यदि तत्र न व्याप्त्यसौ पुरा परैः आकाशबुद्धितादैः कथम एकत्र चेत स्थितिः? तो कथ्यते आकाशबुद्धिश्चित्तादे कथम एकत्र चेत स्थितिः मन्ये बौद्धेभ्यः एवं प्रत्याक्षितम्। यतो हि कथयति सर्वस्य सर्वदेहेषु दोषोऽयं भवतामेव नैवमस्मासु तादृशः। सर्वस्यैव सर्वदेहेषु व्याप्यकत्वव्यवस्थितिः सर्वस्य सर्वात्मकस्य परमात्मनः परमेश्वरस्य सर्वदेहेषु व्यापकत्वव्यवस्थितिः न व्यापकभावेन व्यवस्थितिः। अन्यत् किं व्यापकत्वव्यवस्थितिः इत्यत्र कीदृशः समासः? व्यापकत्व व्यवस्थितिः रामचलाई जी। व्यवस्थितिः शास्त्र व्यवस्थितिः व्यापकता सर्वदेहेषु व्यापकत्व व्यवस्थितिः। व्यापकता अस्ति इति शास्त्रसिद्धो व्यवस्थापितो अस्माभिः व्यापकत्वस्य व्यवस्थितिः इत्यर्थः। अच्छा, व्यापकत्वम् अस्माभिः अतैव व्यापकत्वं व्यवस्थितिः अस्मासु तादृशः दोषः न भवितुमर्हति। भवतामेव तद्दोषः सर्वेषां सर्वदेहस्था संवित् तेन निवार्यते कर्मणाम् आनुरूप्यात् चेत् संविदबाधा न कर्मति। सर्वेषां सर्वदेहस्था तेन निवार्यते
कर्मणाम् आनुरूप्यात् चेत् संवितबाधा कर्म कर्मणाम् आनुरूप्यात् सर्वदेहस्था संवित् यदि क्वचित् परिचिन्ना भवति तो तत् तत्र एवमेव वक्तव्यं यत् कर्मभिः संवितबाधा न भवति। ज्ञानं यथा भाष्ये लिखितं वार्तिककारेण भगवता ज्ञानं कर्म न ढौकते। भाष्यवार्तिके आगच्छति ढुकी ढुकी स्पर्शे इति बहुवारम् आवृत्तम् अस्ति। ज्ञानं कर्म न ढौकते ढुकी स्पर्शात्मकं धातु कर्म ज्ञानं न स्पृशति इति भावः। तद्वदिहापि उक्तम् संवित् केन निवार्यते कर्मणाम् आनुरूप्या चेत् संवित् बाधा न कर्मभिः संवित् न बाध्यते। अकर्म हेतुकेऽप्यस्ति योगिनो वन्यशरीरके न शवत्वं शरीरे स्यात् अन्यथात्मस्फुरणस्थितेः। यतो भवता संवित् बाधा कर्मभिर्न भवति यतोहि कायव्यूहं निर्वान्ति योगिनः कायव्यूहं निर्माय योगशरीरेण अन्यशरीरेषु तत् अन्यशरीराणि यद् निर्माति योगी तेषु शरीरेषु अपि चैतन्यं संवित्वा तिष्ठति वर्तते। शववत् तस्य यतो हि काय तेनेव तेषां चैतन्यत्वं न विखण्ड्यते। तेषां चैतन्यत्वं यथावत् चित्ता यथावत् तेषु तिष्ठति। यतो हि योगिभिर्निर्मितं चित्त संवित्वा चित्त संवित् इत्यस्मिन् सत्ता विद्यमानं भवति। सत्ता सदैव वर्तते। अकर्म हेतुक्यस्ति योगिनोऽन्य शरीरिके नशवत्वं शरीरे स्यात् अन्यात्मस्फुरणस्थितिः। तो अन्यः शरीरः यद् योगिना निर्मान्ति तस्मिन्नपि चित्ता चैतन्य ज्ञप्तिमात्रत्वं सर्वविधं कर्म अनुरूपं करोति। तत्र कर्म निमित्तं चेत् योगेनाप्यत्र संक्रमः। एक कश्चित् ग्रन्थः वर्तते सप्तमे नादे राजरूपेण भोगी च भोगिरूपेण भिक्षुकः यद् जीवयोः परस्परभेदः प्रणवस्य यत् आगमे यत् प्रणवः मन्यते दशमात्रात्मकः प्रणवः वर्तते तद् ये प्राकाम्यसिद्धिः यत्र अस्माभिः अन्तर्दशारे आराध्यते तत्र ये योगिनः नादानुसन्धानं कुर्वन्ति अवस्थिताः सन्ति तेषां जीवभेदः नावशिष्यते। राजरुस एक एव यथा कश्चित् स एव योगी राजरूपेण राजा च भिक्षुरूपेण भिक्षुकः इत्याह सप्तमी तत्र जीवभेदो न वास्तवः। तत्र जीवयोरन्योन्यभेदः नश्यते। स एव योगी राजरूपेण राज्यं करोति, स एव योगी भिक्षुरूपेण भिक्षुचर्यां चरति। और वस्तुतः अर्थात एक एव शिवः योगी नाम योगारूढ़ः यः शिवेन तादात्म्यापन्नः। अतएव यत्र योगिनः भवन्ति योगारूढ़ाः योगिनः सन्ति तत्र राजानः अपि अनुरूपा धार्मिकाः और धर्मेण न्यायेन शासनपरायणाः भवन्ति। एकबोधो बोधशतैरभिभूतो भवेत् तदा तत्र कर्म निमित्तं चेद् योगेनाप्यत्र संक्रमः। एकबोधो बोधशतैरभिभूतो भवेत् सदा। यदि योगी कायव्यूहे आत्मनः स्फुरणं स्यात् और एकेन तेन योगिनः कायव्यूहेन यत् कर्म क्रियते तेन कर्मणा योगबलेन एव तस्य तेषु शरीरेषु संवित् शक्तेः संक्रमणं भवति। और यथा पुरा अस्य आक्षेपः भवति यत् सर्वेषां देह संवित् बाधान कर्मभिः इत्यस्य उपोद्बलकत्वेन अस्य साधकत्वेन अपरा युक्तिः प्रस्तूयते।
एकबोधो योगेन शरीरेषु संवितशक्तिः संक्रमणं भवति। अत एव बौद्धाः संवितशक्तेः संक्रमे न तु कर्म न तु योग न तु एभ्यः एवं न मन्यते। बौद्धानां योगी प्रत्यक्षः भिन्नं भवति। बौद्धानां मते यद् योगी प्रत्यक्षः भवति तद् भिन्नं भवति। अस्माकं मते यद् योगी प्रत्यक्षः तत्र संविदादिषु सत्सु यथावत् भवति, यथा योगिनः व्युत्थितेन योगिना यथा अनुभूयते शब्दस्पर्शादि विषेन्द्रिय विषयाणां यथा अनुभवः भवति तथैव योगशरीरेण अपि योगिनः तद्वदेव अनुभूयन्ते। वस्य ज्ञानं कर्म न ढौगते यद्वा संवित् बाधा न कर्मभिः इति वाक्यांशं वादी प्रत्याक्षेपते। यदि योग शरीरम निर्मितम तो लोके कर्मजनित शरीरवतां मध्ये एक शरीरम तत्र बोधश्च अन्यैरनेक शरीरैः तत्रस्थ ज्ञानैषा विभूयते। यथा वा आकाशात् पतितं शुद्धं वर्षाजलं तडागास्थैः मलिनतो यैरभिभूयते तद्वद् एकबोधः योगी शरीरे वर्धमानः निर्माण चित्तस्थैर्बोधशतैरभिभूतो भवेत् न चैत्थं भवति। तस्मात् कर्माणि न संविद बाधकानि तद्बाधे योगी शरीरस्थ संविदो अन्य निर्मित शरीरस्य संविद भेरबाधे योगी चित्तेन परेषां निर्माण चित्तानां व्याप्तिः नियमनं न स्यात्। फलतः स्पष्टम् एतावता न स्पष्टम्। शवत्वं शरीरे स्यात् अन्यात्मस्फुरणस्थितेः। तो एवं विधा बाधा समायाति यदि भवतां मते संविद बाधा कर्म भी न भवति तो एवं भवितुम् अर्हति। फलतः सशरीराणि परशरीराणि निर्मातुं न शक्नुयात्। तुष्यतु दुर्जनन्यायेन निर्मातुः शक्नुयादपि निर्मातुः शक्नुयादपि तदपि तेषु योगी चित्तस्य व्याप्तेः। फलतः स परिशरीराणि निर्मातुं न शक्नुयात्। यो बहुषु शरीरेषु सत्सु यथा योगिनः एक आकाशात् निर्मलं तोयं पतति किन्तु कूपतडागादौ पूर्वमेव मलिनं जलं भवति। तेषां संसर्गेण तज्जलमपि मलिनं जायते। एवमेव योगिना स्वकायव्यूह चित्तनिर्माणादि सामर्थ्येन यदि कश्चित् शरीरम् उत्पादितं तेन तस्य शरीरस्य अन्य मलीमसेषु शरीरेषु संपर्कात् तत्रापि संक्रमः भविष्यति। तो फलतः परशरीराणि निर्मातुं योगी च एकैव शरीरं निर्माति। तस्मात् तुष्यतु दुर्जनतोषन्यायेन यद्यपि सामर्थ्यं योगिनः वरं स्यात् तर्हि अपि तेषु योगिचित्तस्य व्याप्तेः योगिचित्तस्य अन्य यदि बहुषु शरीरेषु चित्तनिर्माणं नाम योगिना चित्तेन यत् निर्मितं संकल्पबलेन तो तस्य अव्याप्तेः अप्रभावित्वात् तेषां निर्माणचित्तानां तदात्मता योगिचित्तात्मता न स्यात्। परिणामतः तानि निर्मितवित्तानि स्वतन्त्राणि स्युः। ते स्वतन्त्रतया व्यवहरिष्यन्ति। तत्प्रभावश्च किं स्यात्? तद्बाधेन परव्याप्तिर्नवा अव्याप्तिस्तदात्मता मोक्षेपि शिवबाहुल्यात् अनायकता भवेत्।
तो येषु बहुषु चित्तनिर्माणेषु उच्चावचत्वं पौर्वापर्यं यद्वा उत्कृष्टत्वापकृष्टत्व इत्यादि बाधा समायाति नानात्वे सति, तो तेषु कश्चिदपि अनायकत्वम् अनेकप्रमुखता भविष्यति। न अनायकता इति अनेकप्रमुखता भवेत् आपतेत अपसिद्धान्तैषः। जी अपसिद्धान्तः भवति यत्र प्रसक्त प्रकरणम् उपेक्ष्य कश्चित् अन्यः परिकल्प्यते। अपसिद्धान्तः न्याये किं भवति? अपसिद्धान्तो नाम पूर्वाचार्यैः यः सिद्धान्तः प्रोक्तः तद्विरुद्धतया इदानीं प्रतिपादनम्। तस्याधिगमहेषित्वे मोक्षे न्यूनाधिके स्थितिः बहूनां नायकत्वेपि नायकत्वं विहन्यते। तथा पंचविधे कृत्ये नानात्वादक्रिया भवेत् या अनन्यसदृशी भूमि सा पराप्रांत भूमिका। अनेक नायकत्वे सति अनेक भूमित्वात् अलक्ष्यता स्यात् इति दर्शयति। अनन्य सदृशी इति या भूमिः या भूमिका अनन्यसदृशी अप्रतिभा अप्रतिमा अद्वितीया केवला सा पराप्रांत भूमिका अंतिमः स्तरः सदाशिवपर्यन्तं च सा भूमिः ततः परं परशिवस्य अनन्त्यं निर्भूमिकं पदम्। आलमन्दार संहिता शैवानां भवति वैष्णवानां? वैष्णवानाम् इति मन्ये आलवन्दार् इति। आलमन्दार यत्र नानात्वं शैवागमिका एवं स्थापयन्ति। प्रासादपदमाश्वस्ता द्वित्राः सन्ति न पंचशः। अनेक नायकत्वे द्वित्रा एव क्वचित् कदाचित् एव शिवतुल्यतां प्राप्ता द्वित्रा एव भवन्ति एकस्मिन् समये। तो आगमिकत्वात् तर्कसाध्यं तु नास्ति, केवलम् आगमे लिखितम् अतैव मन्तव्यम् एवं स्वीकर्तव्यम्। बहूनां नायकत्वेपि नायकत्वं विहन्यसे तथा पंचविधे कृत्ये नानात्वादक्रिया भवेत् नान्यसदृशी भूमिः सा पराप्रांत भूमिका। शिवस्य भूमिका पराप्रांत भूमिका वर्तते। तत्र सद्वितीयत्वम् एभ्यः अपि न स्वीक्रियते। तत्स्थानं कोटिब्रह्माण्डमहाशून्याद् विलक्षणं मानं तस्यापि किमपि विद्यते नैव शाम्भवी। अच्छा, तत्स्थानं कोटिब्रह्माण्डमहाशून्याद् विलक्षणं मानं तत्रापि ये अलवन्दारस्तोत्रम् अत्र जी प्रायशः शैवाः अलवन्दारस्तोत्रं तु संहिता तु अति अर्वाचीना। आलवन्दार् नाम तु वैष्णवेषु पठितम् अस्ति, किन्तु या पुनः अनेक शिवत्वात् सदृशी सा किमनुसार्या परलक्ष्यत्वेन प्राप्या भवेत् न कदापि इत्यर्थः। अनेक शिवत्वात् सर्वसदृशी यह भी क्वचित् वेदेषु तु वर्तते एको रुद्रः न द्वितीयाय तस्थुः। क्वचित् एवं वर्तते, क्वचित् वर्तते एक एव असंख्याता सहस्राणि ये रुद्रादिभूम्यां तेषां सहस्रयोजने अवधन्वानि तन्मसि। तो एवं शास्त्रेषु सर्वविधा वेदेषु तु मन्यते, किन्तु अत्र अनेक शिवत्वात् सर्वसदृशी सा किम् अनुसार्या ईदृशी स्थिति न कदापि इत्यर्थः। अत्र विशेषण आलमन्दार संहिता इति संहिता शब्दश्रवणेन किञ्चित् प्रसङ्गात् प्रश्नः उदेति। संहिता इदानीम् अस्माकं या पूजापद्धतिर्वर्तते सा शुभागमतन्त्रपञ्चकेषु कां संहिताम् आदाय सनकसंहिता सनन्दनसंहिता वसिष्ठसंहिता इत्यादि कां संहिताम् आदाय भवति इति जिज्ञासा वर्तते। आलमन्दार संहिता नहीं अस्माकं पूजा पद्धतिः शुभागम पंचके तो शुभागम पंचकरीत्या अपि वर्तते। नहीं, शुभागम पंचकेपि विभिन्ना पंच संहिताः सन्ति खलु। अच्छा, सनन्दन संहिता सनक संहिता इत्यादि। एक हरित परशुराम संवादयोः त्रिपुरा रहस्ये ज्ञानखण्डे भगवान् परशुरामः पृच्छति भव्याः पूजा पद्धतयः सन्ति, भव्यः
रीत्याः सन्ति श्रीचक्रार्चनस्य और एवं सति केन साधकेन यद्वा श्रीचक्रार्चकेन किम् अनुसर्तव्यम् अस्य कस्य किं नियमितः केनचित् इति पृच्छति परशुरामः भगवान्। तस्य प्रत्युत्तरं दीयते यत् अस्य संहितानाम् उपायेषु बहु न प्रसज्जितव्यम्। संकेतत्रयं मनसि निधाय एव अर्चना क्रियते। एवं येषु सनत्कुमार संप्रदायतः इदानीं शुभागम अस्माकं शाङ्करमते या शङ्कराचार्यवर्याणां पूजा अनुसर्यते तत्तु शुभागम पंचक एव। शुभागम पंचके तत्सु बहुभेदः नास्ति। भेदः वा? क्वचित् कश्चन तु भेदः यथा भूप्रस्तारे कैलासप्रस्तारे मेरुप्रस्तारे तत्रैव ऊहनीयं। यदि भूप्रस्तारे क्रियते तर्हि पृथक्तया क्रियते, यदि कूर्मपृष्ठरे क्रियते तर्हि स्थितिक्रमेण अर्च्यते, वाममार्गेण अर्च्यते अपसव्येन, दक्षहस्तेन तर्पणं क्रियते, वामहस्तेन शुष्कार्द्राभ्यां वामहस्तेन पुष्पाक्षतप्रक्षेपः क्रियते यदि कूर्मपृष्ठे। यदि मेरुपृष्ठे तर्हि संहारक्रमेण क्रियते, यदि मेरुप्रस्थाने तर्हि एवं विधा क्रियते। तत्तु प्रक्रिया क्रमानुसारी वयोवस्था वर्ण और आश्रमादि भेदेन केन कस्मिन् आश्रमे कीदृशक्रमः विधेयः इत्यनुसारेण भवति। तत्र भेदः नास्ति। कामेश्वरः प्रकाशात्मा श्रीत्विषस्तत्र देवता। श्रीतिशस्त ज्ञात्वेवं गुरुवक्त्राब्जात् कृता पूजा महाफला। एवं गुरुमुखात् अधिगत एनं रहस्यं विज्ञाय प्रकाश विमर्शयोर ऐक्यं भवति, यद् बिन्दुत्रिकोणयोर ऐक्यं भवति, एवं मनसि संकल्प्य क्रियते। केषाञ्चित् मते त्रिकोणे बिन्दु एतावता जीवस्य जीवभावः मन्यते, त्वं पदार्थः मन्यते। ये संपूर्ण श्रीचक्रम यत नाड़ी प्राण और जठराग्नि और पुरीअष्टकम और त्रिगुणात्मक शरीरत्रयम् इत्यादौ ये केवलं त्वं पदार्थस्य शोधनं भवति। अनेन शुद्धः त्वं पदार्थः एव वाच्यार्थः एव लक्ष्यार्थः सन् तत्पदार्थस्य लक्ष्यार्थेन ऐक्यं भजते। अर्थात ऐक्यं तु अस्ति एव, किन्तु तत्र केनचित् प्रतिबन्धेन यत् उभयोः भेदप्रतीतिर्भवति सा अपगच्छति। तो केषाञ्चित् मते प्रकाशविमर्शयोरैक्यं मनसि निधाय अर्चना क्रियते, केषाञ्चित् मते पदद्वयोः त्वं पदार्थः और तत्पदार्थयोः, केषाञ्चित् मते अस्माकं मते यत् मया अनुसर्यते तत्र तु वृत्तिविशेष्यत्वभावना वृत्तिविशेष्यत्वभावना यावत्तु बिन्दुत्रिकोणयोर्गतिः, ततः परं तत्रापि आगमिष्यति वृत्ति अविशेष्यत्वभावना। वृत्त्यविशेष्यत्वभावना निर्विकल्पपदार्थोपस्थितिः एव विद्यायाः परमं तात्पर्यं भवति। तो एवं अस्माकं शुभागम पंचके और मिश्रा सव्यापसव्ये भवति। यतो हि गृहस्थादिभिः जी मिश्रं कौलञ्च त्याज्यम् इति नियमात् मिश्रम् अपि स्यात्, कौलं तु सर्वथा त्याज्यं भवति। तत्र मिश्रमपि त्याज्यम् इति पङ्क्तिः दृष्टा। अच्छा तर्हि तु सत्याचारेण वेदप्रामाण्यं स्वीकुर्वन् तत्र वेदप्रामाण्यम् एव स्वीकुर्वतां दक्षिणाचारः भवति। दक्षिणाचाररीत्या एव अस्माभिः निराक्य गुरुक्रमेण तु यतो हि शुभागम पंचकस्य अत्र गौडपादाचार्याणां भाष्यं वर्तते शुभागम पंचकम्। कथं समायाति या पुनः अथवा
संसारस्तारपाल्यत्वात् विषादिमलहारितः ये बात सुविधां भगवन्ति यदा अस्माभिः जी पूजार्चनादिकं क्रियते जी पूजा अर्चनादौ गुरुणा यत् कृतं तत् शिष्येन करणीयं शिष्येन यत् क्रियते तत् यस्मै पूजां जी तो गुरु शिष्य परंपरया यत् आयाति तत् साक्षात् प्राञ्चां ग्रन्थान् विलोक्य तत् सहसा न स्फुरति यत् जी न परिवर्तनीयम् एवं एवं जी क्वचित् अत्र योगिनी तथा योगिन्यः क्वचित् योगिनीनां तर्पणं भवति जी श्रीचक्रार्चनात् पूर्वं केचन न कुर्वन्ति जी यदा केषाञ्चित् मते प्रत्यहं श्रीचक्रार्चनं विलिख्य अर्चना क्रियते ओ जी केषाञ्चित् अवराधो न क्रियते कैश्चित् हम्म, तत्रापि यतिभ्यः गृहस्थेभ्यः वटुभ्यः कं क्रमम् आश्रित्य कीदृशम् अर्चना क्रियते तत्सर्वं गुरुशिष्यपरम्परया एव प्राप्यते जी यदि प्राचीनान् ग्रन्थान् विलोक्य यदि कश्चित् तत्र किमपि नूतनं स्वपार्श्वात् नूतनम् आरभेत् चेत् तत्र जी क्वचित् विसङ्गतिः यद्वा वैगुण्यम् अपि सम्भाव्यते जी तो अस्माभिः स्वगुरुपारम्पर्यं गुरुपरम्परया यत् आपतति तदैव अनुसर्तव्यम् जी प्रामाणिकत्वं तु शैवागमस्य अत्र कौलमतं जनाः न स्वीकुर्वन्ति मिश्रमतं यद्वा सव्यापसव्यमार्गस्था इत्यत्र कश्चित् जी निर्णयः वर्तते कौलमते ऐहिकी सिद्धिः प्राप्यते विभवः भवति किन्तु येषां मनसि बहु अवधानं न भवति जी सर्वेषां भुक्तात्मतां सर्वज्ञत्वेन हेतुना एकार्थानुवर्तनात् एककार्यानुवर्तने एकगुणत्वं कौलाः केवलं देवीम् आराधते जी मिश्राः शिवयोः ऐक्यम् इच्छन्ति जी और अन्ये के सन्ति सिद्धान्तिनः दक्षिणाचार्ये जी शिवस्य समय समयाचारे शिवस्य प्रामुख्येन सर्वं व्यवस्थाप्यते तो शिवाद्वैतेपि मन्ये दक्षिणाचार्य एव तावत् स्वीक्रियते द्वेषादिमलहानितः संसारस्यानुपाल्यत्वात् संहाराय द्वेषादेर्हेतुत्वे तदनन्तरम् एव सृष्टेः सत्त्वात् अथवा अनुपालनमपि न स्यात् स्वात्मविभवपरमानन्दतृप्तिता हेतोः पञ्चविधकृत्यं कृत्यस्य च तन्निष्ठत्वात् शिवनिष्ठत्वात् मुक्तात्मभेदे ये सर्वेषां मुक्तात्मनां सर्वज्ञत्वेन हेतुना एककार्यानुवर्तनात् एककार्यानुवर्तनत्वा तत्र तथापि तद्वत् पञ्चकृत्यानि करोति इति अस्य प्रतिविज्ञाहृदये अस्य क्षेमेन्द्रस्य व्याख्या परिशीलनीया पञ्चकृत्यास्य वादिनः आशंका भवति यदि पञ्चकृत्यविधायकत्वम् अपि न स्यात् नानात्वे सति न एक सर्वज्ञत्वे सर्वेषां मुक्तात्मनां सर्वज्ञत्वेन हेतुना एककार्यानुवर्तनात् यदि सर्वेषां मुक्तात्मनां सर्वज्ञत्वेन हेतुना एककार्यानुवर्तनं स्यात् एककार्यानुवर्तने एकगुणत्वं सर्वज्ञत्वं हेतुः द्वेषादिमनहानिताः संसारस्य अनुपाल्यत्वात् बहु अनवस्था दुरवस्था स्यात् जी अथवा अनुपालनमपि भोगमात्रसाम्यलिङ्गाच्च इति तत्र उच्चारितं खलु भोगमात्रसाम्यलिङ्गाच्च भोगमात्रसाम्यलिङ्गात् च यदा अस्माभिः जगद्व्यापारवर्ज्याः जगद्व्यापारवर्जम् तद्वत् अत्र न स्वीक्रियते अत्र शिवेन शिवस्य स्वात्माभेदेन यस्य प्रत्यभिज्ञा जाता तस्यापि पञ्चकृत्यविधायकत्वं भवति जी तो एवं न स्यात् मुक्तात्मभेदे मुक्तानां नानात्वे सति उन्मुक्ता सतो अनादौ एकस्मिन्नेव शिवे चिता ननु परमशिवस्य पञ्चविधकृत्यस्यानुवृत्तिः किं तस्मिन् शिवत्वस्य आधिक्यात् भवति रागात् वा अन्यः शिवस्य पञ्चकृत्यत्वं पञ्चकृत्ये पञ्चकृत्यपरायणस्य शिवस्य
किम् एकस्यैव शिवस्य पञ्चकृत्यानि भवन्ति अथवा तस्यैव पञ्चकृत्यान् सम्पादयितुं किञ्चित् भेदाग्रहपूर्वकं पञ्चा आक्षेपः केनचित् क्रियते भवेन्मुक्तता मुक्तात्मभेदेऽपि सा तु अनादौ शिवे स्थिता अनुवृत्तिः किमाधिक्यात् रागाद् वा तर्हि दूषणम् अनादि शिवतत्त्वस्य स्वामोदः स्वामोद किं न विद्यते स्वामोदं किं न विद्यते जी तो ये पंचकृत्यस्य पंचकृत्ये औन्मुख्यं कीदृशं भवति पंचकृत्यं कथं करोति शिवः किम् आत्मरतिः आत्मक्रीडाः आत्मरतिः इत्यादिवत् तस्य आमोदं किं न भवति। तो ये पंचकृत्यस्य सर्वत्र राग प्राप्तं वा द्वेष प्राप्तं वा कृत्यं भवति कर्म भवति। तो वादी पृच्छति यदि पंचकृत्य कर्म कर्तृता शिवे कथम् आगतः जी ये कर्तृत्वं तु पशूनां धर्मः वर्तते। कर्म इति कर्तृत्वं राजभिः नियोजिताः तद्वत् कर्म कर्म क्रियते। ये स्वामीवत् स्वाभाविकं शिवस्य नास्ति। जी तदप्यस्ति कर्तृता चेत् तेषां तत्तादृशं च किम् अथ राज्ञो यथा राज कर्म विदधता सुखम् निजं तस्य नहि एत सुखं निजं तस्य नहि एत नहि एतत् कर्मकारणे निजं तस्य नहि एत तद्वत् परमकारणे यदि तत् तर्हि मोक्षेऽपि विशेषः किं निवार्यते। यदि कर्तृता यदि लोकेषु साधारण भृतकादिवत् कर्मचारीवत् तेषां शिवस्य कर्तृत्वं नास्ति किन्तु राजवत् यथा राजा दण्डामात्य सेना इत्यादौ तत्र साक्षात् येषां द्वारेण कारयन्नपि तस्य स्वयं राजरूपेण सुखी तिष्ठति। स्वामोदवत् स्वाभाविकं किं नास्ति अस्त्येव असन्दिग्धं किं नास्ति नाम असन्दिग्धं युवादिना न प्रोक्तं किं नास्ति इति सिद्धान्तिनः एव स्थापितं तन्निदर्शनेन स्पष्टयति यथा राज्ञो राज्यरक्षण प्रजापालनादिकं विदधता निजं सुखं न हीयेत न्यूनतां न याति तद्वत् परमकारणे शिवेऽपि पञ्चकृत्यं विदधता तस्य स्वामोदो न हीयते। परमशिवे विद्यमानं पञ्चविधकृत्यं व्यावहारात्मके जगति वर्तमानात् कृत्यात् विशिष्टं भवता मन्यते तर्हि तदा मोक्षे विशेषः आधिक्यरूपं वैशिष्ट्यं किं कथं निवार्यते न स्वीक्रियते। तथा तस्य यथान्येषां तथा स्युः तस्माद् तस्माद् अनेकात्मतया दोषा आयान्ति तादृशा तस्माद् एकशिवत्वेऽत्र स्थिते नैकस्य बन्धता मोक्षता चोपपद्येत निर्मलं समलं तथा। एवं पशुकल्पानां जीवानां शिवानां वा मोक्षः तस्य परमशिवस्य मोक्षस्वीकारे किं च यथा अन्येषां जीवानां पञ्चविधकृत्यं तथा अस्य परमशिवस्य तु स्वीकारे अनेकात्मतया तादृशा दोषा आयान्ति उपतिष्ठन्ते तस्माद् एकशिवत्वं स्वीक्रियताम्। तदेवाह एकशिवत्वं स्वीक्रियताम् तदैवाह तस्माद् एकशिवत्वे एकशिवत्वं स्वीक्रियतां तदेवाह तस्माद् एकशिवत्वे इति अत्र स्थिते अस्मिन् तस्माद् एकशिवत्वे अत्र स्थिते नैकस्य बन्धता मोक्षता चोपपद्येत निर्मलं समलं तथा। बन्धता मोक्षता च अनुपपद्येत निर्मलम् इति विश्वमये च तस्मिन् समलं रूपं तस्य विश्वोत्तीर्णे च निर्मलम् इति स्वरूपद्वयं च युक्तिमत् स्यात्। अन्यच्च अनेकशिवानां जन्मादिर्युगपत् युगपत् संभवात् तत्र हेतुमः तथा रूप शिवत्वादिति। अन्यदर्शने बौद्ध वेदान्तादौ रूपद्वयं युक्तिमत् स्यात् जन्मादिर्युगपत् न च
संभवः स्यात् तथा रूपशिवत्वादन्यदर्शने। अन्यदर्शने बौद्धवेदान्तादौ अनेक परमात्मतायाः दूषणं सम्प्रसज्येत। अत्र तु न। अत्र वादिषु अस्मासु शैवदार्शनिकेषु द्वेषं कुर्वताः ते तवबोधस्य एकत्वे एकेश्वरत्वस्वीकारे तस्य बन्धता नास्ति, बन्धतादि अस्ति। तस्मिन् बन्धमापन्ने एकात्मत्वात् सर्वेषां जीवानां सहैव बन्धादिकं प्राप्यते। तथा इह शैवशास्त्रे कदाचनापि न इत्यन्वयार्थः। ये बौद्धस्य मन्ये अस्मा शैवदार्शने द्वेषं कुर्वता तव बौद्धस्य, ये बौद्ध कमपि ईश्वरं न स्वीकुर्वन्ति। कुर्वन्ति वा एते बौद्धाः? बौद्धाः ईश्वरं स्वीकुर्युः इति मन्ये चरण, अन्यथा तेषाम् अनुष्ठानादिकं ते अनुष्ठानादिकं सर्वं शून्यं भजति। तेषां कश्चित् अनुष्ठानमेव अनुष्ठानस्य फलम्। अच्छा, ईश्वरस्य जगत्कर्तुः ईश्वरस्य मतं तत्र नास्ति। जगत्कर्तृत्वेन न, किन्तु इदानीं बुद्धस्य क्रियते बुद्धस्य ईश्वरत्वम् अस्मदादिभिः स्वीक्रियते। तैः बुद्धप्रतिमासु किं क्रियते, कीदृशी भावना स्यात्? बुद्धप्रतिमासु एकलव्यस्य द्रोणाचार्यादिवत् भावना क्रियते। बौद्धप्रतिमासु जगत्कर्तृत्वं नाधीयते। बौद्धप्रतिमादीनाम् अर्चना अस्माभिः बौद्धप्रतिमासु ईश्वरत्वं स्वीक्रियते। यतो ईश्वरः बुद्धः भगवतः नवमः अवतारः नारायणस्य, तस्य अवतारे अस्माभिः ईश्वरबुद्धिः क्रियते। किन्तु बौद्धैः यतो हि जगत्कर्तृत्व ईश्वरस्य अस्वीकारात् बौद्धाः तत्र ईश्वरबुद्धिं न इच्छन्ति। तो अनेन वादिमतम् अपि स्वमनसा कल्पितं मन्ये। तेऽपि शैवशास्त्रे कदाचनापि न इत्यन्वया। तद्वत् एकस्यैव आत्मनः शरीरस्य अङ्गभेदः, इमौ हस्ताव इमौ पादाव इति भिन्नता अस्ति। एव विचित्रता अस्ति। यथा वा एकस्मैव नेत्राङ्गस्य आन्ध्यं पीडादि भवति, तथैव एकस्यैव परमशिवस्य कुक्कुरशूकरकीटपतङ्गादि पतङ्गमानाः मानवदानवरूपा नानाशरीरता वर्तते। अस्मिन् जगत् शिल्पिनो अद्भुतशिल्पचातुरी मुख्यप्रत्यक्षोदाहरणे विश्वब्रह्माण्डे। अत्र अस्मिन् विश्वब्रह्माण्डे नानात्वे नानाशरीरात्मत्वे स्थिते सिद्धान्तरूपेण स्वीक्रियते वर्तमाने च कैवल्ये मोक्षे विशेषता भिन्नत्वं न्यूनाधिक्यं वा नास्ति। यहापि तन्नाना अनुरूपग्राह्यग्राहक भेदात् ये मायाधः ये सन्ति जीवा भवाः, एतावता ते सर्वे आत्मनः शिवैक्यत्वम् अनुसन्धीयते। सकला प्रलयाकल विज्ञानाकलाः मंत्रा मंत्रमहेश्वरादयः इमे येषाम् आत्मनः शिवसद्भावे कापि शंका न भवति, प्रतिपत्तिः न भवति। इतः मायाधः मायातत्त्वात् अधस्तने पुरुषपर्यन्तानां कञ्चुकिता भवति। और येषामपि अधस्तनेषु साधारणेषु तत्र केवलं विप्रतिपत्ति एव तावत् भवति। स्वयमपि अन्यथा ग्रहणं भवति, येषाम् अन्यथा ग्रहणं भवति। सर्वज्ञत्वादिरूपेण सर्वे एव शिवाः स्थिताः व्यापकाश तथा सर्वे सर्व एव आत्मसंविदः। एतस्यामप्यवस्थायां नामभेदो न विद्यते। हतं केनैकरूपत्वं सामान्येऽपि व्यवस्थिते। तो अस्मिन् अवस्थायां नामभेदः अपि न विद्यते और केनैकरूपत्वं सामान्येऽपि व्यवस्थिते। शिवत्वेन विशेषोऽस्ति शावलेयादिवद्यथा। शावलेयादिवद्यथा। शावलेयादौ शावलेयत्वेन। अच्छा, शावलेय ये शावले 120 किञ्चिदेव समाप्य
किञ्चित् पञ्च पञ्च द्वित्रिनिमेषाः लगिष्यन्ति। अधुना सर्वभेदाभावे हेतून् प्रदर्श्यते युगपद् इत्यदि। युगपद् भोजनशयनादीनां सर्वे क्रियाः क्रियमाणत्वात् सम्मतत्वात् शास्त्रैः सिद्धमहात्मभिश्चानुमोदितत्वात् अमत्सरात् एतावता विश्वसम्पत्तिः सर्वविधज्ञानवान् ज्ञानत्वात् सर्वैः अचित्रता भेदभावः सिद्धः इति शेषः। शैवे शिवमहिम्नि नानात्मभावे विविधरूपेण वर्तमाने अथवा शैवे शिवमयत्वे अभेदवादिनी एकत्वे सर्वस्य सर्वरूपत्वं सर्वात्मत्वम् अवारितम् अखण्डितम्। यथा पुष्पदन्तोक्तिः त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं ऋतवः त्वमवापस्त्वं व्योम त्वं धरणिरात्मा त्वमेति च परिच्छिन्नामेव त्वयि परिणता बिभ्रतिगिरम्। नविदुमस्तत्तत्त्वं वयमिह तु यत्त्वं न भवसि तथा पृथक् किमपि तत्त्वं वयं न विद्मः। तो शैवे तासु व्यक्तिषु वैलक्षण्यं गवादीनां न ते हास्ति कदाचन किंचन मुक्तेषु निर्विशेषत्वात् केन ऐक्यं तत्र वार्यते। युगपत् सर्वकार्यत्वा सम्मतत्वादमत्सरात् तावता विश्वसम्पत्तेः सर्वज्ञत्वादि चित्रता। नानात्मभावे शैवे वा भेदवादिनी सर्वस्य सर्वरूपत्वं सर्वात्मत्वम् अवादितम्। तो शैवे अनात्मभावः नास्ति और भेदवादिनी शैवे वा भेदवादिनी सर्वस्य सर्वरूपत्वं सर्वात्मत्वम् अवादितं। सर्वत्र शिवस्यैव सर्वात्मत्वम् अत्र स्थापितं भवति। अनन्तशक्तियोगित्वात् अलुप्तत्वात् स्वशक्तिषु स्थितं शिवत्वं सर्वत्र विशेषात् शैववादिनाम् एकत्वेन ततो ज्ञेया शिवता सर्वगोचरा। अनन्तशक्तियोगत्वात् शिवस्य अनन्तशक्तियुक्तत्वात् स्वशक्तिषु आत्मशक्ति विषये तस्याः विमर्शशक्तेः अलुप्तकत्वात् अक्षीणत्वात् शैववादिनां शैवमतावलम्बिनां विशेषात् विशेषरूपेण सर्वत्र शिवत्वं स्थितम्। तत्राह न्यायकुसुमाञ्जलाौ उदयनः सर्वज्ञता तृप्तिरनादिबोधः स्वतन्त्रता नित्यमनुक्तः अनन्तशक्तिश्च विभोर्विधिज्ञा षडाहुरङ्गानि महेश्वरस्य सर्वज्ञता नित्यतृप्ति अनादिबोध स्वातन्त्र्यं नित्यमलुप्तशक्तिः अनन्तशक्तिश्च। एभ्यः महेश्वरस्य शक्तयः सन्ति। आसु शक्तिषु संवलिताः सबलिताः परमेश्वरस्य कदानीमपि येषां लोपः विमर्शशक्तेः लोपः न भवति। नित्यमलुप्तशक्ति दृक् केषाञ्चित् मते नित्यमलुप्तदृक्शक्तिवान् दृक्शक्तिः न दृशुर्दृशैर्विपरिलोपो विद्यते अविनाशित्वात्। एवं विधः तस्य यदि वादिना आशंकितं तस्य लोपः कथं न भवति, एवमेव न भवति, यतोहि शिवः अनन्तशक्तिमान्। स्वशक्तिषु स्थितं शिवत्वं सर्वत्र विशेषात् शैववादिनाम् एकत्वेन ततो ज्ञेया शिवता सर्वगोचरा। एकत्वेन शैववादिनां विशेषात्, यतोहि एकत्वेन शिवः स्थितः तर्हि एकत्वेनैव स्थितः। यत्र अनेकत्वेन स्थितः इति तेषां पूर्वं निरासः जायते, यत्र नैव स्थितः तेऽपि निराकृताः सन्ति। एवं विशेषतः विशेषात् शैववादिनी समयिनः सन्ति, तेषां मतं प्रमाणं भवति। स्थितं शिवत्वं सर्वत्र विशेषात् शैववादिनाम् एकत्वेन ततो ज्ञेया शिवता सर्वगोचरा। शिवता सर्वगोचरा भवति एकत्वेन। तत्र नास्तिक षड्दर्शनीषु प्रतिपादनादिविधौ शिव एव सर्वत्र अवस्थितः। यतोहि नास्तिकाः अपि शिवेन अनधिष्ठिताः स्वमतं प्रतिपादयितुं न शक्नोति। विशेषरूपेण सर्वत्र शिवः स्थितः शैवमतावलम्बिनां विशेषेण, यतोहि तेषां मुख्यत्वं तेषां सिद्धान्तस्य ये युक्तिभिः अपि एवं साध्यते। और अन्ये ये मतावलम्बिनाः सन्ति भिन्नवादी भेदवादिनः यद्वा
शून्यवादिनः येषु अपि शिवः सर्वत्र सर्वात्मभावेन वर्तमानः, किन्तु इमे तथा न जानन्ति विवदन्ति च। एवं स्थिरं शिवत्वं सर्वत्र विशेषात् शैववादिनाम् अनन्तशक्तियोगित्वात् लुप्तात् स्वशक्तिषु। अत्र सर्वज्ञता नित्यतृप्ति अनादिबोधः। ये सर्वज्ञता ब्रह्म विष्णु रुद्र इति येषां विद्यातत्त्वेऽन्तर्भावः, शुद्धविद्यातन्ते तत्त्वेऽन्तर्भावः। अनादिबोधः रुद्रस्य भवति, स्वतन्त्रता ईश्वरस्य भवति, नित्यमलुक् दृक् शक्तिः सदाशिवस्य भवति, तदनन्तरम् अनन्तशक्तिः भवति। ये अस्माभिः न्यासादयः क्रियन्ते भगवन् सलाई महाभागाः सन्ति, जी रामसलाई महाभागाः, सन्ति। तो येषां ये अहं भवानुषां तदा कर षडङ्गन्यासादिकं क्रियन्ते अस्माभिः, तत्र सर्वज्ञता नित्यतृप्ति अनादिबोध स्वतन्त्र नित्यमलुप्तशक्ति अनन्तशक्ति इति ये वाञ्छाकल्पतायाः न्यासादौ यत् अस्माभिः क्रियते तत्सर्वम् एनमेव सिद्धान्तं पुरस्कृत्य भवति। जी स्वामी पदः। सर्वस्य सर्वरूपत्वं सर्वात्मत्वम् अवारितम् अनन्तशक्तियोगित्वात् अलुप्तत्वात् स्वशक्तिषु स्थितं शिवत्वं सर्वत्र विशेषात् शैववादिनाम् एकत्वेन ततोज्ञेयः शिवता सर्वगोचरा। तस्मात् कारणात् सर्वगोचरा शिवता। तो एवं स्थिते सर्वदिक्के शिवतत्त्वे यदनुच्यते तस्मिन् ज्ञाते अथवा अज्ञाते शिवतत्त्वम् अनिवार्यम्। इदानीम् अग्रिमे सप्तमे आनिके शिवतत्त्वं ज्ञानाज्ञानात् परतरं भवति। शिवतत्त्वस्य शिवत्वे सति अपि तस्य निवार्यते, सति एव स्थाप्यते। एवं शिवतस्य सर्वात्मभावे सति एव सर्वं सिद्ध्यति इति सप्तमी आनिके श्वतः आरभिष्य श्वः मन्ये समापयिष्यामः। उपायचतुष्टयानां वर्णनं भवति, तदनन्तरं ग्रन्थकर्तुः प्रशस्तिः वर्तते, तत्र वंशावलिः एतावता भविष्यति श्वः। ॐ स्फटिकरहितवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे ददतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विविधभूषं दक्षिणामूर्तिमीडे दक्षिणामूर्तये तुभ्यं पटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। ओ नारायण।